दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिः गोमाता गुहजन्मभू दीर्घाक्ष्यै नमः ॐ दरहासोज्ज्वलन्मुख्यै नमः ॐ गुरुमूर्तये नमः गुणनिधये नमः ॐ गोमात्रे नमः ॐ गुहजन्मभुवे देवेशी दन्दनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता ॐ देवेश्व्यै नमः ॐ दण्डनीतिस्थायै नमः ॐ दहराकाशरूपिण्यै नमः ॐ प्रतिपन्मुख्यराकान्त तिथि तिथिमण्डलपूजितायै नमः कलात्मिका कलानाथा काव्यालापविनोदिनी स सचामर वाणी सव्यदक्षिणसेविता ॐ कलात्मिकायै नमः ॐ कलानाथायै नमः काव्यालापविनोदिन्यै नमः ॐ सचामररमा सव्यदक्षिणसेवितायै नमः आदिशक्तिरमेयात्मा परमापावनाकृतिः अनेककोटिब्रह्माण्ड जननी दिव्यविग्रहा ॐ आदिशक्त्यै नमः नमः ॐ आत्मने नमः ॐ परमायै नमः ॐ पावनाकृतये नमः अनेककोटिब्रह्माण्डजनन्यै नमः ॐ दिव्यविग्रहायै नमः क्लीङ्कारी केवला गुहा कैवल्यपददायिनी त्रिपुरात्रिजगद्वन्द्या त्रिमूर्तिस्त्रीदशेश्वरी ॐ क्लींकार्ये नमः केवलायै नमः ॐ गुह्यायै नमः ॐ कैवल्यपददायिन्यै नमः ॐ त्रिपुरायै नमः ॐ त्रिजगद्वन्द्यायै नमः ॐ त्रिमूर्त्यै नमः त्रिदशेश्वर्यै नमः